सर्वं श्रीभामहे समस्तपापक्षयं श्रीमद्भामहे सह गुरुमस्य अस्माकं नमः सुगन्धिं पुष्टिवर्धनं गुरुभाविगणपतिं वन्दे सूर्यशशाङ्कदक्षिणयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं वरदं वन्दे शिवं शङ्करं तत्पुरुषानविद्महे नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रिगुण्डकाय त्रिगुणान्धकाय त्रिकार्तिकालाय कालाय नीलकण्ठाय मृत्युञ्जय नमः भवे भवेदादिभवे भवे भवस्तमान् भवोद्भवाय त्रिदलं त्रिगुणाकारं त्रिनेत्रं क्षत्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं त्रिशाकै बिल्वपत्रं चाच्छिद्रै गोफलै शुभैः तव भोजनरिष्यामि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहाराम् एकबिल्वं शिवार्पणं सालग्रामे एकबिल्वं शिवार्पणं देवेशं भाषणं हिन्दुशङ्करं पृच्छते सर्वपापेभ्यः एकबिल्वं शिवार्पणं श्रीमद्महामहेश्वरप्रीत्यर्थं बिल्वभद्राय श्रवणाय गुण्महे समे गामण्डामराभाय मह्यं रामेश्वरो वैश्रवणो दधातु कुबेराय दन्तिकोटितः श्रेषो अश्वमेधशतान्तः कोटिशन्यप्रधानेन एकबिल्वं शिवार्पणम् ఏకంచ ప్రజల నుండి సహాయ సహకారములను తెలంగాణ రాష్ట్రం దేశంలో అత్యున్నత స్థాయికి ఎదుగును.